प्रधानमंत्री नरेंद्र मोदी उक्तवान् यत् सार्वजनिक निवेशे वृद्धिः वित्तसंकल्पस्य सर्वोत्तम उपलब्धिः। सार्वजनिक निवेशः समेध्य 50,000,700,000,000 प्रधानमंत्री उक्तवान् यत् ऐषमः वर्षे 4 कोटि ग्रामीण परिवारेभ्यः पेयं जलं प्रदास्यते। 80 लक्ष आवासानां निर्माणं भविष्यति। संसदः द्वयोः सदनयोः राष्ट्रपतेः अभिभाषणस्य अनन्तरं धन्यवाद प्रस्तावे चर्चा आरब्धा। सत्तापक्षेण नीतिगत उपक्रमाणां प्रभावी क्रियान्वयनम् अधिकृत्य उक्तम्। विपक्षिदलेन विकासं समीक्षमाणानि क्षेत्राणि अधिकृत्य स्वीयविचाराः उपस्थापिताः। उत्तरप्रदेशे निर्वाचनरणे सर्वाणि राजनीतिकदलानि निर्वाचनप्रचारार्थं सर्वात्मना प्रयतन्ते। तत्र विधानसभा निर्वाचने भाजपादलीयाः दिग्गजनेतारः प्रचारार्थं संलग्नाः। जनसभाः गृहं गृहं प्रति प्रचारश्च क्रियते। देशे शिथिला कोरोना गतिः। राष्ट्रव्यापी सूच्यौषध प्रदानाभियानान्तर्गतं साम्प्रतं यावत् 80,67,100,000,000 कोरोनारोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। रूस यूक्रेन संकटमालक्ष्य पोलैंड रोमानिया देशे प्रायः 3,000 अमेरिकीय सैनिकानां प्रकल्पनाय आदेशः। अमेरिकीय राष्ट्रपतिः जो बाइडेन इत्येषः आदेशं प्रदत्तवान्। उक्तवान् यत् पूर्वीय यूरोपे स्वीय नाटो संघटनस्य सहयोगिनां सहायतायै सदा तत्परः अमेरिका देशः। अपि च क्रीडावार्तासु वेस्ट इंडीज देशे अंडर-19 विश्वचषक प्रतियोगिता अनुवर्तमाना अस्ति। यत्र भारतीयं दलं प्रतियोगितायाः उपान्त्यचक्रं प्रविष्टवत्। ऑस्ट्रेलियां विरुध्य क्रीडिते उपान्त्यचक्रे भारतेन 96 धावनाङ्कैः विजयः अधिगतः आसीत्। अभिवादये, अहमस्मि ऋचा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। संसदः द्वयोः सदनयोः बुधवासरे मुख्यरूपेण राष्ट्रपतेः अभिभाषणस्य अनन्तरं धन्यवाद प्रस्तावे चर्चा आरब्धा। एकतः सत्तापक्षेण नीतिगत उपक्रमाणां प्रभावी क्रियान्वयनम् अधिकृत्य उक्तं। तत्रैव विपक्षिदलेन विकासं समीक्षमाणानि क्षेत्राणि अधिकृत्य स्वीयविचाराः उपस्थापिताः। राष्ट्रपतेः अभिभाषणस्य प्रारम्भं भाजपा सांसदा चन्द्रप्रभा कृतवती। विशेषतया सा उत्तरप्रदेशे प्रशासनेन विहितानां कार्याणाम् उल्लेखं कृतवती। यत्र तया प्रदेशे सूच्यौषधप्रक्रियायाः सफलता, महिला सुरक्षादि विषयाः उल्लिखिताः। तत्रैव विपक्षनेता मल्लिकार्जुन खड़गे राष्ट्रपतेः अभिभाषणम् आलक्ष्य सम्बोधयन् प्रशासनं महार्घता विषये नैव नियन्त्रणस्य आरोपेण आरोपितवान्। लोकसभायामपि चर्चावधौ सत्तापक्षद्वारा कोविड प्रबंधन, अर्थव्यवस्था, निर्धन कल्याण सन्निभेषु प्रकरणेषु प्रशासनस्य उपलब्धयः प्रस्तुताः। विपक्षेण च तावत् नैकेषु प्रकरणेषु प्रशासनस्य कार्यजाते असन्तोषः प्रकटितः। ध्येयं यत् कोविड संक्रमणं ध्यात्वा वित्तसत्रं राज्यसभायां लोकसभायां च पृथक् पृथक् समये आयोज्यमानमस्ति। मंगलवासरे देशस्य वित्तमन्त्री निर्मला सीतारमण वित्तसंकल्पनापत्रं प्रस्तुतवती। अस्मिन् एव वित्तसंकल्पपत्रे सविस्तरं विचारविमर्शाय प्रधानमन्त्री नरेंद्र मोदी गतदिने भारतीय जनता पार्टी इति दलेन आयोजितं कार्यक्रमं सम्बोधितवान्। अथ विकासोन्मुखं वित्तसंकल्पपत्रम् अधिकृत्य कार्यकर्तृभिः समं संवादं कृतवान्। प्रधानमन्त्री नरेंद्र मोदी कथितवान् यत् ऐषमः वित्तसंकल्पनापत्रस्य उद्देश्यम् आत्मनिर्भर भारतस्य, आधुनिक भारतस्य च निर्माणमस्ति। सः उक्तवान् यत् देशः आत्मनिर्भरः अथ आधुनिकः भवेत् इति अस्ति महदावश्यकम्। ऐषमः केन्द्रीये वित्तसंकल्पनापत्रे अनेकानि तादृक् महत्वपूर्णानि प्रावधानानि सन्ति येन देशः आधुनिकः भवेत्। ये समय नए अवसरों का, नए संकल्पों की सिद्धि का समय है। बहुत जरूरी है कि भारत
आत्मनिर्भर बने और आत्मनिर्भर तो बने ही, आत्मनिर्भर भारत की नींव पर एक आधुनिक भारत का निर्माण हो। सः कथितवान् यत् विगतेभ्यः 7 वर्षेभ्यः प्रशासनेन अनारतं विधीयमानैः निर्णयैः एव देशस्य अर्थव्यवस्थायाः अनुदिनं विस्तारः विधीयमानः अस्ति। अत्रान्तरे प्रधानमन्त्रिणा तदीय प्रशासनेन विहिताः नैके हितप्रदाः नीतिनिर्णयाः उल्लिखिताः। प्रधानमन्त्री कथितवान् यत् वित्तसङ्कल्पनापत्रं निर्धन मध्यम वर्ग युवाधारितं चास्ति, येन तेषां मूलभूत आवश्यकतायाः पूर्णाः भवेयुः। इस बजट का भी फोकस गरीब, मिडिल क्लास और युवाओं को बुनियादी सुविधाएं देने और आय के स्थायी समाधानों से जोड़ने पर है। हमारी सरकार मूलभूत सुविधाओं के सैचुरेशन पर काम कर रही है। श्री मोदी उक्तवान् यत् जगज्जनाः एकं सशक्तम् अथ सुदृढं भारतं समीहन्ते। श्रीमता मोदिना कथितं यत् वित्त प्रारूपे जैविक कृषिकार्येण समम कृषिकार्यस्य आधुनिकीकरणे अपि अवधानता अस्ति। ड्रोन प्रविधेः प्रयोगपुरस्सरं कृषिकार्यं भविष्यति, येन कृषिकार्यं भूयोऽपि सरलं लाभप्रदं च स्यात्। अन्नदाता येन ऊर्जादाता भवेत्, तदर्थम् अनारतम् अभियानानि प्रचाल्यमानानि सन्ति। आज समय की मांग है कि भारत की कृषि भी आधुनिक बने, नए तौर तरीके अपनाएं, किसान पर बोझ कम हो। देश की कृषि को टेक्नोलॉजी आधारित और केमिकल फ्री बनाने के लिए बड़े कदम इस बजट में उठाए गए हैं। युगपदेव प्रधानमन्त्रिणा केन बेतवा परियोजना 80 लक्ष आवास निर्माण प्रावधान सीमावर्ती ग्रामाणां विकास पर्वतमाला योजना सन्निभानां महत्वपूर्णानां उपक्रमाणाम् उल्लेखं कृत्वा उक्तवान् यत् एतेन देशस्य समग्र विकासः जायते। तेनोक्तं यत् प्रधानमंत्री गतिशक्ति योजनायाः अंतर्गतं 100 किलोमीटर मिताः नूतन राष्ट्रीय राजमार्गाः निर्मास्यन्ते। प्रधानमंत्री प्रतिपादितवान् यत् देशस्य अर्थव्यवस्थायाः आधारः सुदृढः अस्ति, समुचितदिशि च द्रुतगत्या वर्धमानः अस्ति। नदियों को लिंक करने के अनेक प्रस्ताव इस बजट में हैं। विशेष रूप से केन बेतवा को लिंक करने के लिए जो हजारों करोड़ रुपए का प्रावधान किया गया है, उससे यूपी और एमपी के जो बुंदेलखंड क्षेत्र है, वहां की तस्वीर बदलने वाली। उत्तर प्रदेशे निर्वाचन रणे सर्वाणि राजनीतिकदलानि निर्वाचन प्रचारार्थं सर्वात्मना प्रयतन्ते। उत्तर प्रदेशे विधानसभा निर्वाचने भाजपा दलीयाः दिग्गज नेतारः प्रचारार्थं संलग्नाः। जनसभाः गृहं गृहं प्रति प्रचारश्च क्रियते। अस्मिन्नेव क्रमे गृहमन्त्री अमित शाहः अद्य अनूपशहर लोनी चेति क्षेत्रयोः दलाय जनसभाः करिष्यति। अपरतः रक्षामन्त्री राजनाथ सिंहः अद्य उत्तर प्रदेशे नौगवा कांठ कुदरकी चेति विधानसभा क्षेत्रेषु निर्वाचन रणं योक्ष्यति। राजनाथ सिंहः जनसभां सम्बोधयित्वा दलस्य कार्यकर्तृभिः साकं वार्तामपि करिष्यति। तथा च उत्तर प्रदेशे भाजपा प्रशासनस्य द्वारा कृतकार्यविषये वक्ष्यति। राज्य विकासस्य क्रमः यथावस्थमेव प्रचलेत्, एतदर्थं दलाय प्रचारं करिष्यति। अपरतः उत्तर प्रदेशे चतुर्थचरणाय नामाङ्कनं कर्तुम् अद्य अन्तिमं दिनमस्ति। देशे कोरोना महामारी विरुद्ध संघर्षे सूच्यौषध प्रदानाभियानान्तर्गतं जनाः जवीयगत्या सूच्यौषधं स्वीकुर्वन्ति। राष्ट्रव्यापी सूच्यौषध प्रदानाभियानान्तर्गतं साम्प्रतं यावत् 80,67,अधिकैकशतकोट्यधिकानि कोरोनारोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। गत 24 होरायां 48 लक्षाधिक कोरोनारोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। 15 तः 17 वर्षेभ्यः किशोरेभ्यः टीकाकरणं तीव्रगत्या प्रचलति।
सम्पूर्णे अपि देशे कोरोना संक्रमणस्य नवेषु प्रकरणेषु अपचितिः दृश्यते। प्रतिदिनं 2 लक्षतः न्यूनानि प्रकरणानि समायान्ति। दैनिक सक्रिय प्रतिशतता चापि 10% अल्पप्रायः अस्ति। परं साम्प्रतमपि कतिपयेषु राज्येषु स्थितिः चिन्ताकुला वर्तते। तत्रैव जगति साम्प्रतं यावत् 17,38 कोटितः अपि अधिकानि प्रकरणानि सन्ति। एतेषु तावत् अमेरिकायां सर्वाधिकानि कोरोना संक्रमणस्य प्रकरणानि पुष्टिं गतानि सन्ति। अत्रान्तरे विश्व स्वास्थ्य संघटनेन कोरोना प्रतिबन्धेषु शिथिलतां नैव आचरितुं परामर्शः प्रदत्तः अस्ति, यतोहि संक्रमणेन पीडितानां जनानां मृत्युप्रतिशतता चिन्ताकुला अस्ति। Omicron was first identified just 10 weeks ago. Almost 90 million cases have been reported to WHO, more than were reported in the whole of 2020. We're now starting to see a very worrying increase in deaths in most regions of the world. We're concerned that a narrative has taken hold in some countries that because of vaccines and because of Omicron's high transmissibility and lower severity, preventing transmission is no longer possible and no longer necessary. Nothing could be further from the truth. More transmission means more deaths. We're not calling for any country to return to so-called lockdown, but we're calling on all countries to protect their people using every tool in the toolkit, not vaccines alone. It's premature for any country either to surrender or to declare victory. छत्तीसगढ़े गतदिनात् एकं राष्ट्रम् एकं राशनपत्रम् इति योजनायाः प्रारम्भः सञ्जातः। एतदनु एषा योजना साम्प्रतं 35 राज्येषु केन्द्रशासितप्रदेशेषु चापि सञ्चाल्यमाना अस्ति। अनया योजनया देशस्य प्रायः राष्ट्रियखाद्यसुरक्षा अधिनियमस्य अन्तर्गतं गणयन्ति 96.8% जनसंख्या लाभान्विता भवति। छत्तीसगढ़स्य प्रवासी NFSA इत्यस्य लाभार्थिनः साम्प्रतमपि सम्पूर्णे देशे कस्मादपि हट्टकात् उचितमूल्ये एव खाद्यान्नानि क्रेतुं शक्नुवन्ति। 19-2000 वर्षे अगस्त मासे एकं राष्ट्रम् एकं राशनपत्रम् योजनायाः अन्तर्गतं राज्येषु केन्द्रशासितप्रदेशेषु 56 कोटितः अपि अधिकसुवार्यता आदानप्रदान प्रक्रिया समङ्किता। नवीनेन अथ नवीकरणीय ऊर्जा मंत्रालयेन 6 सौरसंयंत्र स्थापना कार्यक्रमे सरलता प्रक्रियायाः प्रवर्तनार्थं निर्देशाः प्रकाशिताः सन्ति। एतस्य रूफटॉप सोलर प्रोग्राम इति 6 सौरसंयंत्र स्थापना कार्यक्रमस्य अन्तर्गतं आवासीय उपभोक्तारः स्वयं विक्रेतृ माध्यमेन 6 सौरसंयंत्राणि स्थापयितुं शक्नुवन्ति। नव व्यवस्थानुसारं 6 सौरसंयंत्र स्थापनाय इच्छुकाः लाभार्थिनः राष्ट्रीय वेबफलके स्वीय आवेदनानि प्रेषयिष्यन्ति। लाभार्थी बैंक विवरण सहिताः आवश्यकाः सूचनाः प्रदास्यति, यत्र अनुदानराशिः हस्तान्तरिष्यते। जनता सूच्यते यत् कस्मिन् अपि सामाजिक समाचारपटले प्रकाशितेषु भ्रामकसूचनासु न विश्वासं कुर्यात्, यत्र उच्यते यत् 6 सौरसंयंत्र स्थापनाय भारत प्रशासनम् अनुदानराशिः प्राप्त्यर्थं पञ्जीकरणशुल्कं भविष्यति इति। एतस्मिन् सम्बन्धे प्रामाणिकसूचना मन्त्रालयस्य अधिकारिके वेबफलके www.mnre.gov.in अथवा अस्मिन् पटले www.solarrooftop.gov.in इत्यत्र उपलम्भयिष्यते। रूस यूक्रेन संकटम् आलक्ष्य पोलैंड रोमानिया देशे प्रायः 3,000 अमेरिकीय सैनिकानां प्रकल्पनाय अमेरिकीयः राष्ट्रपतिः जो बाइडेन इत्येषः आदेशं प्रदत्तवान्। उक्तवान् च यत् पूर्वीय यूरोपे स्वीय नाटो संघटनस्य सहयोगिनां सहायतायै अमेरिका देशः सदा तत्परः अस्ति। वेस्ट इंडीज देशे अंडर-19 विश्वचषक प्रतियोगिता अनुवर्तमाना अस्ति, यत्र भारतीय दलं प्रतियोगितायाः उपान्त्यचक्रं प्रविष्टवत्। ऑस्ट्रेलियां विरुध्य क्रीडिते उपान्त्यचक्रे भारतेन 96 धावनाङ्कैः विजयः अधिगतः आसीत्। भारतपक्षतः दलनायकः यशः धुलः अस्ति, तेन 10,100 धावनाङ्काः अर्जिताः आसन्। निर्णायचक्रीया स्पर्धा भारतस्य इंग्लैण्डं देशेन समं फरवरी 5 तिथौ आयोजयिष्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।